केतनयेमान आयुष्मानो गोषमानो वीरिषः वीरान्मानो रुद्रभामितोपधीर्हविष्मन्तौ नमसा विधेमते आरार्ते गोग्नमधुपूरुषग्ने क्षयद्वीरायसं नमस्मेतेऽस्तु रक्षाजनादेव ब्रूच्यदा जनः शर्म यच्छद्विवरः सुगिस्तकन्तवानमृगन्न भीममवातृमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्नोपन्तसेना परिणो रुद्रस्य हेतिर्वृणक्तपरित्वेदस्य धर्मतरगायो अवस्थिरामगवद्व्यस्तनुष्वमेढ्वस्तोकायतनयाय मीडुष्टमशिवतमाशिवो नः सुमना भव परमे वृक्षाय धन्यदाय कृतं वसानाचरविनाकं बिप्रदाकैः विकिरितविलोहित नमस्तेऽस्तु भगवः यास्ते सहस्रकं हेतयोऽन्यमस्मन्नोपन्तताः सहस्राणि सहस्रधा बाहोस्तव एतयः तासामीशानो भगवः पराचीना मुखाकृति सहस्राणि सहस्रसोऽयुर्ध्राजिभूम्याम् तेषाकं सहस्रयोजनेव धन्वानि धर्मसि अस्मिन्महच्चन्नवे अन्तरिक्षे भवादि नीलग्रीवास्थितकण्ठाः सर्वाधाक्षमाचराः नीलग्रीवास्थितकण्ठादिवगुन्रुद्रा उपसृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासकवर्दिनः येऽन्येषु विद्यन्ति पात्रेषु पिबतो जनानो ये पदां पदरक्षा इलमृदा विविधः ये तेऽर्थ।